चतुर्दशाध्याये नान्यं गुणेभ्यः कर्तारम् इति श्लोकेन भगवता सर्वमपि कार्यं सत्वादिगुण परिणामभूतमेव इति प्रदर्शितमस्ति। नान्यं गुणेभ्यः कर्तारम् इति श्लोकेन श्रद्धादीनामपि श्रद्धा आहारः यज्ञः तपः एतेषामपि सत्वादि गुणपरिणामत्वं सत्वादि विकारभूतत्वम् अवश्यम् अङ्गीकर्तव्यमेव इति प्रदर्शनाय अस्मिन् अध्याये श्रद्धादिषु सात्विकत्वमस्ति, नाम सत्त्वगुणविकारत्वम् इति प्रदर्शनाय अयम् अध्यायः प्रवृत्तः इति अयम् अवान्तरप्रयोजनम् इति उच्यते। मुख्यं प्रयोजनं तु जीवेषु त्रैविध्यप्रदर्शनं, तदेव मुख्यं प्रयोजनं। जीवेषु त्रैविध्यप्रदर्शनं तत्र निमित्तं भवति तत्र श्रद्धादिषु सात्विकत्वादि प्रभेदात् प्रभेदः इति किञ्चित् अत्र विवरणं क्रियते। श्रद्धा द्विविधा भवति, वृत्तिरूपा श्रद्धा अन्या, स्वरूपभूता श्रद्धा भिन्ना। स्वरूपभूतश्रद्धा या वर्तते तां श्रद्धाम् अनुसृत्य जीवत्रैविध्यविचारः। या च श्रद्धा वृत्तिरूपा श्रद्धा इति स्वीक्रियते, तादृशश्रद्धा प्रभेदेन वृत्तिरूपश्रद्धादीनां सात्विकादिप्रभेदश्च इति भेदेन इदानीं चिन्तनं क्रियते। अर्जुनप्रश्नस्य किं मूलमिति भाष्यकारैः एवं विवेचना क्रियते। पूर्वाध्याये तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि इति पूर्व अध्यायान्ते भगवता प्रतिपादितम्। तत्र अयमंशः गृहीतः ज्ञात्वा शास्त्रविधानोक्तम् इति अंशः। एवञ्च शास्त्रविधानोक्तं ज्ञात्वा यः कर्म करोति सः उत्तमां गतिम् आप्नोति इति पूर्वप्रकरणे इदम् आगतमस्ति। अस्मिन् अध्याये अर्जुनस्य अयं प्रश्नः शास्त्रविधानोक्तम् अज्ञात्वापि कर्म कुर्वतः सात्विकत्वं वा राजसत्वं वा तामसत्वं वा इति प्रश्नः। एवञ्च ज्ञात्वा अत्र प्रथमश्लोके ये शास्त्रविधिम् उत्सृज्य इति पङ्क्तौ शास्त्रविधेः उत्सर्जनं नाम त्यागः नाम अत्र अज्ञानमेव। एवञ्च ये शास्त्रविधिं न जानन्ति तेऽपि इदानीं कर्म कुर्वन्ति, तेषां का गतिः इति प्रश्नस्य आशयः वर्तते। एवञ्च अत्र त्यागः कः भवति? शास्त्रविधिं नैव जानन्ति खलु, तर्हि त्यागः कः जातः? उत्सृज्य इत्यस्य अर्थः परित्यक्तो भवति इत्युक्ते कृष्णः वेदः अधिगन्तव्यः सरहस्यः इति वेदवाक्येन यद्विहितमस्ति, नाम शास्त्रज्ञानं सम्पादनीयमिति, तादृशविधिं त्यक्त्वा नाम न जानन्ति इत्यर्थः। अनेन शास्त्रविधिम् उत्सृज्य नाम शास्त्रविधानं श्रुतिस्मृतिचोदनाम् अज्ञात्वा न ज्ञात्वा
ये केवलं लोकाचारप्रामाण्येन इदानीं लोके पिता अनुतिष्ठति पुत्रोपि अनुतिष्ठति सः शास्त्रविधिं न जानाति एवं रीत्या लोकाचारप्रामाण्येन यः अनुतिष्ठति तत्र कथं सात्विकत्वादिकं चिन्तनीयम् इति अर्जुनप्रश्नस्य आशयः। सात्विकी वा तामसी वा राजसी वा इति त्रैविध्यं प्रदर्शितम्। तत्र श्रद्धाभेदनिरूपणावसरे एवं वाक्यं प्रयुक्तमस्ति भगवता सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत श्रद्धामयोऽयं पुरुषः यो यच्छ्रद्धः स एव सः इति श्लोकः वर्तते। अत्र सत्त्वानुरूपा इत्यस्य द्विधा व्याख्यानं क्रियते। सत्त्वं नाम चित्तम् इति व्याख्यानमुक्तमस्ति। चित्तानुरूपा श्रद्धा इयं प्राकृतश्रद्धा इति अस्माभिः व्यपदिश्यते। द्वितीयं व्याख्यानमस्ति सत्त्वं नाम जीव एव, जीवस्वरूपरूपा या श्रद्धा अस्ति सापि श्रद्धा एव, स्वरूपभूता श्रद्धा। एवञ्च यः यच्छ्रद्धः नाम सात्विक श्रद्धा उपेतः सः सात्विकः इति कथ्यते। राजसश्रद्धोपेतः राजसः, तामसश्रद्धोपेतः तामसः। एवञ्च यच्छ्रद्धः इत्यस्य अयमर्थः सात्विकश्रद्धः सात्विकः, राजसश्रद्धः राजसः, तामसश्रद्धः तामसः इति जीवस्वरूपानुसारिणी श्रद्धा एका, एवं प्राकृतसत्त्वादिगुणविकारभूता श्रद्धा अपरा च सापि श्रद्धा। तां श्रद्धामादायापि विभागः क्रियते। अत्र कश्चन विचारः क्रियते। अग्रिमश्लोके देवान् यजन्ते सात्विकान् देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः इति श्लोकः। अत्र सामान्यतः द्वेधा व्याख्यानं क्रियते। अत्र स्वरूपश्रद्धामादाय यदा व्याख्यानं क्रियते, यद्यपि सः स्वरूपभूतः सात्विकः नाम स्वरूपश्रद्धया युतः, सः देवानेव यजते, सः देवपूजामेव करोति। एवञ्च देवान् यजन्तः ते सात्विकश्रद्धाः एव भवन्ति। एवञ्च शास्त्रविधिम् अजानन्तोपि ये श्रद्धापारवश्यात् देवान् पूजयन्ति तेषां ते सात्विकाः भवन्ति इति एको विषयः। ये तु स्वरूपभूतश्रद्धया नाम राजसश्रद्धया युताः ये भवन्ति ते नाम स्वरूपभूतश्रद्धायमादाय विचारः। ते यदि इन्द्रादिदेवान् यजन्तः अपि परन्तु ते यक्षरक्षांसि यजन्तः भवन्ति। नाम इन्द्रादिनाम्ना यक्षाः एव तत्र पूजां स्वीकुर्वन्ति इत्याशयः। एवञ्च स्वरूपभूतश्रद्धया युतः यः जीवः इन्द्रादिदेवान् पूजयति सः तत्र इन्द्रादिदेवानेव पूजयति, तत्र विप्रतिपत्तिर्नास्ति। यः राजसश्रद्धया युतः भवति सः यदि देवान् इन्द्रादिदेवता नाम्नादिना इन्द्रादिनाम्नैव पूजयति चेदपि तत्र यक्षरक्षांसि तन्नामकानि यक्षरक्षांसेव पूजयति सः, न तु मुख्यतः इन्द्रदेवादीन्, यः इन्द्रः एवं इन्द्रादिनाम्ना प्रसिद्धः। ये तु तामसश्रद्धया युताः स्वरूपभूत तामसश्रद्धया युताः भवन्ति ते तु भूतप्रेतगणान् तन्नाम्ना विद्यमानान् इन्द्रादिनाम्ना विद्यमानानेव यजन्तः भवन्ति। इन्द्रादिपूजां कुर्वन्तोपि इन्द्रादिनाम्ना विद्यमानान् देवानेव यजन्तः भवन्ति इति भेदः। एवञ्च स्वरूपभूतश्रद्धाभेदेन
ते तु वस्तुतस्तु इदानीं ते भिन्न इन्द्रादिदेवता नाम्ना एव पूजां कुर्वन्ति, परन्तु ते स्वरूपभूतश्रद्धया न अन्विताः चेत् तर्हि ते अन्यदेवतापूजामेव यक्षरक्षांसि एवं तत्र भूतान् प्रेतगणांश्च पूजयन्तो भवन्ति। एवञ्च यो इदानीं श्रद्धा स्वरूपभूता स्वीकृता इति कृत्वा स एव अर्थः स्वीकार्यः इति विशिष्य तस्य निरूपणं तात्पर्ये भाष्ये च इदानीं प्राकृतश्रद्धामादायापि विभागः प्रदर्शितः, तात्पर्ये च स्वरूपश्रद्धामादाय विभागः कश्चन प्रदर्शितः वर्तते। एवञ्च इदानीं सत्त्वादिगुणविकारभूतश्रद्धादीनां प्रभेदः यदा चिन्त्यते तदानीम् अयं प्रभेदः वर्तते। इदानीं गीतोक्तः प्रभेदः यः वर्तते सः इदानीम् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपः तथा दानं तेषां भेदमिमं शृणु इति क्रमेण तस्य निरूपणं क्रियते। अत्र बहु विचारः न क्रियते, केवलं अत्र मूले आयुस्सत्त्वबलारोग्यसुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्याः आहाराः सात्विकप्रियाः इति श्लोकव्याख्यानं तात्पर्ये एवं क्रियते। हृद्यं पश्चान्मनोहारि प्रियं तत्कालसौख्यदं भेदः प्रदर्शितः अस्ति। सुखदं दीर्घसुखदं रस्यम् अभ्याससौख्यदम् इति तत्र प्रमाणमेकं प्रदर्श्य यस्य भोजनानन्तरमपि भोक्तुमिच्छा जागर्ति पुरुषस्य सेवानन्तरमपि पुनर्मे भूयात् इति इच्छा यदा उत्पद्यते तादृशः आहारः हृद्यः इति कथ्यते। अयं हृद्यः इति यः उपयोगकाले भोक्तुं नाम सौख्यप्रदं भवति तत् प्रियम् इति उच्यते। एवञ्च उपयोगकाले एव तस्य सौख्यम् अनन्तरं पुनः सौख्यं पुनः मे भूयादिति इच्छा न भवति, तादृशञ्च प्रियमिति उच्यते। यच्च सकृदुपयुक्तं दीर्घकालं सुखं ददाति तच्च सुखदमित्युच्यते। बहुवारोपभोगे एव येन सौख्यं भवति तच्च रस्यम् इति उच्यते। एवं रीत्या भाष्यकारैः प्रमाणमेकं प्रदर्श्य व्याख्यानं कृतं वर्तते। एवञ्च हृद्यं प्रियं रस्यं सुखदम् एतेषां भेदः प्रदर्शितः अस्ति। यातयामम् इत्यादीनामपि व्याख्यानं किञ्चित् भेदेन कृतमस्ति। एकस्यैव अहं किञ्चित् वदामि। गतरसम् इत्यस्य पूर्वं स्वादु पश्चादन्यथा जातं यद्भवति तच्च गतरसम् इति व्याख्यानं कृतमस्ति। एतत् प्रदर्शनावसरे निर्णये इदं प्रदर्शितमस्ति तात्पर्ये इदं कथं नियन्तुं शक्यते। कुतः इत्युक्ते एकस्यैव वस्तुनः पुरुषभेदेन कस्यचित् तस्य साधुत्वं भवति, अन्यस्य च स्वादुत्वं न भवति। एवञ्च पदार्थेषु एकस्यैव पदार्थस्य स्वादुत्वम् अस्वादुत्वं च लोके अनुभूयते। एकः पदार्थः कस्यचित् स्वादु भवति, अपरस्य च अस्वादु इति भवति। तर्हि इदं कथं नियन्तुं शक्यते? इदं तामसम् इदं राजसम् इति नियन्तुं कथं शक्यते इति तत्र उच्यते। शुद्धभागवतानां तु स्वभावापेक्षयैव तु स्वादुत्वादिविजानीयात् पदार्थानां न चान्यथा। एवञ्च पदार्थधर्ममवलम्ब्य इदं न निर्णीयते अस्माभिः, किन्तु ये शुद्धभागवतधर्म अनुष्ठातारः वर्तन्ते नाम स्मृत्यादिषु इत्यादिरूपेण नाम स्मृतिकर्तारः सर्वेपि भागवताः, तेषां निर्देशानुसारेण इदं स्वादु एवं तामसादिप्रभेदमूलभूतगुणानां प्रभेदः, न तु आहारपदार्थे विद्यमानस्वादुत्वादिकम् आदाय इदं स्वादु। अन्यथा इदानीं शास्त्रेषु बहूनां निषेधः वर्तते, तस्य स्वादुत्वं च अनुभूयते अन्यैः। तर्हि इदं निषिद्धम् इदं विहितम् इत्यत्र किं निमित्तम् इत्युक्ते विहितत्वादेव तस्य साधुत्वं
अभिहितत्वादेव तस्य निषिद्धत्वं यथा इति निश्चीयते तद्वदेव शुद्धभागवतानां स्वभावापेक्षया एव इदं सर्वं निश्चीयते इति तत्र नियमः कश्चन प्रदर्शितः वर्तते। एवञ्च एवं रीत्या तामसं परिचक्षते इति अत्र विवरणं तु कृतमेव वर्तते, अतः अत्र बहु विवरणं न करोमि। किञ्चित् अग्रे मनःप्रसादसौम्यत्वं मौनम् आत्मविनिग्रहः इत्यत्र कश्चन विशेषः प्रदर्शितः। केवलं मौनम् इत्यस्य एवं व्याख्यानं क्रियते, मौनं नाम मननशीलत्वम् इत्यर्थः। एवञ्च मननशीलत्वमेव अत्र मौनं विवक्षितम् इति अभिप्रायः। किं नाम मननशीलत्वम् इत्यस्य तस्य अर्थविवरणं क्रियते। आचार्योपदेशात् यत् ज्ञानं जायते तद् आगमजन्यज्ञानं भवति, इदमेव पाण्डित्यमिति निर्दिश्यते। तदनन्तरं युक्त्या यस्य अनुसन्धानं क्रियते तत् मननं भवति। मननस्य नैरन्तर्येण यत् चिन्तनं, मननस्य नैरन्तर्येण अनुष्ठानं यद्भवति तदेव मौनमिति मौनशब्देन अत्र उच्यते। एवञ्च मौनं नाम मनःप्रसादसौम्यत्वं, मौनं नाम अत्र अयं मानसः धर्मः, मननशीलत्वं यदस्ति अयं मानसं तपः, मौनम् इदं मानसं तपः इति वक्तुं शक्यते। अतः मननशीलत्वम् इति भाष्यकारैः तत्रैव विशिष्य व्याख्यानं प्रदर्शितं वर्तते, इदं मौनम् इति। एतदनन्तरं अग्रे ओं तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः इति श्लोकव्याख्यानावसरे तात्पर्येपि भाष्येपि इदम् उक्तमस्ति। इदं कुतः आरब्धम् इत्युक्ते एवं विभागः प्रदर्शितः। पूर्वं विभागः सात्विकादि आहारादिषु विभागः प्रदर्शितः सात्विकराजसतामसभेदेन। तत्रैव इदानीं पुनः भेदः प्रदर्श्यते। तत्रैव एकं निमित्तं सामान्यरूपेण उच्यते। आहारेषु यज्ञादिषु च तपस्सु च सर्वत्रापि ओं तत् सत् इति यदि एतद् निर्देशः यदि भवति तर्हि आहारादिषु सात्विकत्वं भवति, अन्यथा तु न भवति इति तत्रैव प्रभेदप्रदर्शनाय इदम् उच्यते इति आशयः। कः तस्य किञ्चित् विवरणं क्रियते। ओं तत्सदिति निर्देशः इत्युक्ते आहारस्वीकारदशायां वा यज्ञादिषु च ओं पठनपूर्वकमेव तत्र आहारस्वीकारो वा तपसः आचरणं वा यज्ञाद्यनुष्ठानं वा कर्तव्यम् इति प्रथमः अर्थः। ओं इति निर्देशपुरस्सरमेव आहारादीनां स्वीकारः, यज्ञादीनाम् अनुष्ठानं सर्वं कर्तव्यं। कुतः? तत्र बीजं प्रदर्शितमस्ति। ओं इत्येतत् विष्णोः नाम। एवञ्च विष्णुना एव इदं नाम आहारादिस्वीकारे विष्णुरेव अन्तःस्थित्वा नियामकः भवति इत्यनुसन्धानार्थमेव ओम इति प्रथमतः निर्देशपुरस्सरम् इदम् अनुष्ठानं कर्तव्यम्। एवञ्च सर्वेषु कर्मसु इदम् अपेक्षते। ओङ्कारपठनपूर्वकम् अनुष्ठाने सति तत्र विष्णुकारयितृत्वाद्यनुसन्धानं यथा भवेत् तदर्थमेव ओङ्कारस्य उच्चारणं कर्तव्यम् इति एकः अर्थः। इतोपि अर्थचतुष्टयं वर्णितमस्ति। अहम् एकम् अर्थम् उक्त्वा अग्रे गच्छामि। तत् इति वर्तते। तदित्यनभिसन्धाय फलं यज्ञतपःक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः इत्यस्य भाष्ये एकं व्याख्यानमस्ति, तात्पर्ये एकं व्याख्यानं वर्तते। अत्र अन्वयः एवं भाष्ये प्रदर्शितः। तत् फलं मे स्यात् इत्यनभिसन्धाय, तदित्यस्य फलमित्यनेन तत् फलं मे स्यादित्यनभिसन्धाय इदानीम् एतेषाम् अनुष्ठानं कर्तव्यम् इति एकं व्याख्यानम्।
एवञ्च अत्र तत् शब्दस्य फले अन्वयः एवञ्च तत्फलं मे स्यादित्यनभिसन्धाय इदं यदि यज्ञतपःक्रियाः दानक्रियाश्च यदि क्रियन्ते मोक्षकाङ्क्षिभिः क्रियन्ते इति एकः अन्वयः प्रदर्शितः। परन्तु तत्र तात्पर्ये इतोपि एकः अर्थः वर्णितः तदिति भिन्नं पदम् इदञ्च अर्थः वर्तते एव फलम् अनभिसन्धाय इत्यर्थः वर्तते तदिति तु तदुद्देशेन तदिति इत्यस्य तदुद्देशेन नाम भगवदुद्देशेनैव सर्वं कार्यं कर्तव्यं भगवत् उद्देशेनैव एवञ्च ब्रह्मोद्देशेन एवं फल अनभिसन्धानपूर्वकम् इदं कर्म कर्तव्यम् इत्यर्थः वर्णितः। एवञ्च तदित्यस्य द्वेधा अन्वयवर्णनं कृतं अनभिसन्धानम् एवञ्च ब्रह्मोद्देशकत्वं नाम सर्वत्र विष्णुप्रेरणया विष्णुप्रीत्यर्थम् इत्यनुसन्धानम् अपेक्षते इति मुख्यः आशयः। एवञ्च यज्ञ तपःक्रियादिषु सर्वत्रापि उद्देश्यत्वं ब्रह्मणः एव भवेत् विष्णुप्रीत्यर्थमेव सर्वं कर्तव्यं तदानीमेव मोक्षप्राप्तिर्भवति। एवञ्च तदित्यनभिसन्धाय फलं यज्ञतपःक्रियाः इत्यस्य व्याख्यानद्वयम् अत्र प्रदर्शितमस्ति। द्वितीयम् इतोपि अस्ति सदिति। अत्र कः अर्थः इत्युक्ते शास्त्रोक्तविधानं परित्यज्य इति अत्र अर्थः उत्सृज्य इत्यस्य परित्यज्य इत्येव अस्य अर्थः। एवञ्च शास्त्रोक्तविधानम् उत्सृज्य परित्यज्य यदि स्वेच्छामात्रेण यदि प्रवर्तते सः सिद्धिं न प्राप्नोति इति परां गतिं मोक्षं वा नाप्नोति तस्मात् शास्त्रं प्रमाणं मे एवञ्च शास्त्रं प्रमाणं मे कार्याकार्य व्यवस्थितौ इदं मया कार्यम् इदं न मया कार्यम् इत्यत्र प्रमाणं किम् इत्युक्ते शास्त्रमेव। एवञ्च वाक्यात् प्रवृत्तिः वाक्यात् निवृत्तिः एवञ्च शास्त्रमेव प्रमाणम् एवञ्च शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहार्हसि। अतः शास्त्रविधानं यद्वर्तते तद् अनुसृत्य त्वया कर्म कर्तव्यम् इति। एवञ्च अनेन क्रमेण इदं योजितमस्ति। तात्पर्ये इदम् उच्यते यदा इदानीम् इच्छादिषु किञ्चित् वैलक्षण्यमपि प्रतिपाद्यते उत्तमस्त्रीणां विषये इच्छा अयमपि कामः इत्यनेन नित्यनरकप्राप्तये एतादृश इच्छायाः अपि योजना कृता अस्ति। एवञ्च स्वोत्तमस्त्रीणां विषये या इच्छा भवति सापि इच्छा नाम यथा लक्ष्म्यादिविषये एवम् उत्तमदेवतास्त्रीणां विषये यदि इच्छा भवति तादृश इच्छा नित्यनरकप्राप्तये एव भवति इत्यपि उक्तमस्ति। अयोग्येषत्वकामाच्च लोभाच्च आत्मसमर्पणे तत्त्ववेदिषु कोपाच्च तमस्तेषां न दुर्लभम् इति तात्पर्यपङ्क्तिर्वर्तते। एवञ्च अत्र निरूपणावसरे इदमेव उक्तमस्ति कदाचित् असुरदेहप्राप्तिः केषाञ्चित् भवति यथा प्रह्लादादीनां देवाः शापबलादेव प्रह्लादादित्वमागताः। इदानीं यथा जयविजयादीनां हिरण्यकशुपादि रूपेण जनिः भागवतादिषु श्रूयते शापबलात् तर्हि तेषाञ्च न सः स्वभावः कुतः इत्युक्ते तत्र सदृष्टान्तम् इदम् उपपाद्यते हेतुतः सोऽन्यथाभावः रक्तता स्फटिके यथा अतो नित्यश्च नाप्येषः स्वभावविनिवर्तकः। कदाचित् किं भवति योजना भवति नाम शापबलात् देहादिसम्बन्धो भवति परन्तु सः सम्बन्धः मूलभूतस्वभावविनिवर्तकः न भवति। स्वभावे तत्र स्वभावविनिवर्तकः सः न भवितुमर्हति इति स्वभावविनिवर्तको न भवति इति अनेन निरूपणं क्रियते। एवञ्च अस्मिन् अध्याये तत्र कामद्वैविध्यं
इत्यादि रूपेण स्वभावे वैचित्र्यं प्रतिपादयितुमेव अयम् अध्यायः प्रवृत्तः इति भाष्यकाराणाम् आशयः इति उक्त्वा अहं विरमामि. பதினெட்டாவது அத்தியாயம். இந்த அத்தியாயம் ரொம்ப பெருசு. அதனுடைய சரீரத்திலையும் ரொம்ப பெருசாக இருக்கு, விஷயத்திலையும் ரொம்ப பெருசு. இது எல்லாத்தையும் இங்கே சொல்ல முடியாது. ஈஸ்வரே கர்த்திருதா புத்தி சத்வோபாதேயதா அந்திமே சத்வோபாதேயதாந்திமே ஸ்வகர்ம பரிணாமச்ச சாஸ்திர சாரார்த்த உச்சியதே அப்படின்னு இங்கே சங்கிரகம்.